अद्य संस्कृतदिवसावसरे अहं संस्कृतविषये किञ्चित् वक्तुं प्रयासं करिष्यामि। पुण्यभूरस्माकमिदं भारतवर्षं महापुरुषाणां ऋषीणां चाविर्भावः काले काले सुलभ अत्र भूमौ। चिन्तयतु यत् भाषा इति कश्चन महान् वटवृक्ष इति। अस्य वटवृक्षस्य मूलं खलु संस्कृतम्। अतः संस्कृतम् अवश्यमेव ज्ञेयम्। अस्माकं दैनन्दिनजीवने संस्कृतस्य व्यवहारः दृश्यते। वयं यद्यद् वस्तु व्यवहारं तेषां संस्कृतनामानि ज्ञाप्यन्ते। संस्कृतेन चतुर्विधः संस्कारः क्रियते। पठनसंस्कारः, भाषणसंस्कारः, लेखनसंस्कारः, श्रवणसंस्कारश्चेति। संस्कृतेन छात्रा नीतिशिक्षा दर्शनज्ञानञ्च प्राप्तवन्तः। व्याकरणपाठेन तेषां भाषाबोधः जायते। यन्त्रगणके अपि संस्कृतस्य उत्तमव्यवहारो दृश्यते। संस्कृतस्य तथा भारतविद्याया पाठदानं पाठग्रहणञ्च सर्वेषु पृथिव्यां सर्वेषु विश्वविद्यालयेषु परिलक्ष्यन्ते। आयुर्वेदविद्या, ज्योतिर्विद्या, धातुविद्या इत्यादीनां विविधानां विद्यानां पाठदानं पाठग्रहणं च परिलक्ष्यन्ते। सर्वेषां मूलं खलु संस्कृतम्। मनीषिभिः संस्कृतस्य अनन्यता स्वीकृता। प्राचीनलिपिसम्पादनेन संस्कृतस्य गुरुत्वं वृद्धिर्भवति बहिर्विश्वे। उपनिषत् तथा वेदान्तविद्यया अस्माकम् आध्यात्मिकी उन्नतिर्भवति। अस्माकं मानसिकशक्तिम् आहरणार्थं संस्कृतपाठम् अवश्यमेव ज्ञेयम्, अवश्यमेव कर्तव्यम् इति